पुरुषो लङ्केशगृहभञ्जनः भूतावासो वासुदेवो वसुस्त्री भुवनेश्वरः श्रीरामदूतः कृष्णश्च लङ्काप्रासादभञ्जनः कृष्णस्तुतः शान्तः शान्तिदो विश्वपावनः विश्वभोक्ता च मूर्तिघ्नः ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगोलाङ्गुलीमाली लाङ्गूलहतराक्षसः समीरतनुजो वीरो वीरमारो जयप्रदः जगन्मङ्गलदः पुण्यश्रवणकीर्तनः पुण्यकीर्तिः पुण्यगतिः जगत्पावनपावनः देवेशोजितरोदश्च रामभक्तिविदायकः।